श्रीमन्तं चमू कृष्णशास्त्री महोदयं निवेदयामि प्रास्ताविकं भाषणं करोतु इति। पूजनीयाः श्री वीरेशानंद महाराजाः, श्री सुरेश महोदय, रामकृष्ण महोदय, सभायाम् उपस्थिताः मातरः, भगिन्यः तथा च संस्कृत विश्वविद्यालयानां पूर्वकुलपतयः, भारतशासनस्य पूर्वसचिवाः, संस्कृत विद्वांसः, अन्ये च भ्रातरः। अस्मिन्नेव महानगरे संभाषण आंदोलनस्य संभाषण शिबिरस्य प्रारम्भः अभवत्। सः प्रारम्भः अभवत् इति ह्यः एव कश्चन मां स्मारितवान्। कश्चन दूरभाषां कृत्वा पृष्टवान्, महोदय मम नाम स्मरति वा? 81तमे वर्षे भवान् मम गृहम् आगच्छति स्म, वृष्ट्याम् आर्द्रः भूत्वा सैकल् यानेन आगच्छति स्म इति। सः उक्तवान् प्रथम सम्भाषण शिबिरस्य छात्रः अहम् इति। तदा अहम् उक्तवान् प्रथम सम्भाषण शिबिरस्य न, भवान् द्वितीय सम्भाषण शिबिरस्य छात्रः इति। हनुमन्तनगरे द्वितीय सम्भाषण शिबिरमासीत्, जयनगरे प्रथम सम्भाषण शिबिरमासीत्। जनार्दन हेगडे महोदयः कृष्णशास्त्री मिलित्वा तदा प्रथम शिबिरं चालितवन्तौ। एवम् आरब्धं शिबिरचक्रं 35 वर्षाणाम् अनन्तरम् इदानीं संभाषण शिबिर चालने प्रशिक्षणं प्राप्तवन्तः 35 देशेषु सन्ति। एवं केनचित् केचन जनाः कार्ये निमित्तभूताः भवन्ति, तथा भगवतः एतस्मिन् कार्ये निमित्तभूताः केचन आरम्भं कृतवन्तः। अनन्तरं निमित्तभूताः बहवः एतत् कार्यं विश्वे सर्वत्र नीतवन्तः। इदानीम् एतत् किञ्चन वैचारिकम् आन्दोलनम्। केवलम् अद्य एतत् भाषा आन्दोलनरूपेण न स्थितम्। यदा कार्यारम्भः अभवत् तदा संस्कृत भारती इति संस्थायाः नाम न आसीत्। वयम् एतत् उक्तवन्तः संस्कृत संभाषण आन्दोलनम्। यद्यपि हिंदू सेवा प्रतिष्ठानस्य संस्कृत विभागः आश्रयदाता आसीत्, तथापि वयम् आन्दोलनं वदामः स्म संस्कृत संभाषण आन्दोलनम्। एवम् आरम्भे यत् संभाषण आन्दोलनम् आसीत्, तद् आन्दोलनम् इदानीं किञ्चन वैचारिक आन्दोलन रूपं प्राप्नुवत् अस्ति। किं वैचारिकम् आन्दोलनम्? भाषा केवलं विचाराभिव्यक्तये न, विचाराभिव्यक्तिः विचाराणाम् आदान प्रदानं यदि भाषायाः उद्देश्यं केवलम् अस्ति तर्हि अन्यभाषा अपि अस्ति। कन्नड भाषयापि विचाराणाम् आदान प्रदानं भवति, तमिळ् भाषया भवति, हिंदी भाषया भवति, स्पेनिश भाषया भवति। संस्कृतेन किमर्थम्?